अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। संसदः प्रावृट् सत्रं प्रवर्तमानमस्ति। सदनद्वये महत्वपूर्णानि विधायिकार्याणि सूचीबद्धानि। तावत् लोकसभायाम् उपस्थापनार्थम् अथ चर्चार्थं वित्तसम्बद्धं विधेयकम् अस्ति सूचीबद्धम्। राष्ट्रपतिपदासीना द्रौपदी मुर्मु अद्य ओडिशा राज्यस्य यात्रां कुर्यात्। रेलमार्गतः भुवनेश्वरतः प्राप्नुयात् बरहमपुर स्थलम् असौ। विभिन्नेषु कार्यक्रमेषु तत्र राष्ट्रपतेः अस्ति सहभागिता। पश्चिमैशिया क्षेत्रे प्रवर्तमानाः कूटनीतिकप्रयासाः पुनः विफलताङ्गताः। ईरान देशमालक्ष्य कठोरः दृष्टिङ्गतः डोनाल्ड ट्रम्प इत्येषः। असौ उक्तवान्, ईरान मिथ्याधिकारपरं वक्तव्यं प्रकाशयति, नैव निर्मातुं शक्नोति परमाणुवास्त्रम्। स्यूटा इत्यत्र अवैध प्रवासन विषये चर्चायै यूरोपीय संघस्य आपत्कालिकोपवेशनम् अद्य। यूरोपीय संघस्य सदस्यदेशाः कृतवन्तः कठोर कार्याचरणपरम् अभियाचनम्। तत्रैव पूर्वोत्तरभागेषु तन्निकटस्थलेषु च अतिवृष्टिपरा सञ्चेतना। जम्मूकश्मीरे मेघविस्फोटेन अकस्मात् जलौघेन च जनजीवनम् अस्तव्यस्तम्। एकः जनः तत्र मृतङ्गतः। अपि च ग्लास्गो राष्ट्रमण्डलक्रीडासु भव्य प्रदर्शन कृतवताम् अथ स्वर्णपदकप्राप्तानां भारतीय मुष्टिक्रीडकानां दिल्ली विमानस्थानके अभवत् भव्यं स्वागतम्। क्रीडकाः समवेतस्वरेण कथितवन्तः यत् एशियन् गेम्स् प्रतियोगिता अधुना अस्माकं लक्ष्यम्। साम्प्रतं वार्ताः विस्तरेण। संसदः प्रावृट् सत्रं प्रवर्तमानमस्ति, यत्र लोकसभायाः कार्यजातं गतदिने अपि कोलाहलमध्ये स्थगितं जातम्। प्रशासनेन विपक्षिसदस्यानां कोलाहलमध्ये एव ऐषमः भारतीय सांख्यिकीय संस्थान विधेयकम् अथ ऐषमः बैंकारी बहिः साक्ष्य विधेयकं सदनसमक्षम् उपस्थापितम्। I rise to move for leave to introduce the Indian Statistical Institute Bill 26 to provide for a comprehensive statutory framework to the Indian Statistical Institute to excel as a globally recognized center in statistical sciences and allied fields, and to provide for matters connected therewith or incidental thereto. तत्रैव लोकसभायाम् अद्य अनेकानि विधायिकार्याणि सूचीबद्धानि सन्ति। तावत् लोकसभायामेव ऐषमः सुप्रीं कोर्ट संशोधनाख्यं विधेयकं गतदिने पारितं गतम्। तावत् वित्तमन्त्रिपदासीना निर्मला सीतारमणः लोकसभायां बैंककारी बहिः साक्ष्य विधेयकं प्रस्तुतवती। एतस्य विधेयकस्य मुख्यमुद्देश्यं बैंक सम्बद्धानां विवरणानां न्यायालयेषु साक्ष्यरूपेण उपस्थापनपरायाः विधि प्रक्रियायाः आधुनिकीकरणम् अस्ति। So I rise with your permission to move for the leave to introduce a bill to provide for law relating to evidence with respect to bankers' books and to align it with contemporary digital banking practices and for matters connected therewith or incidental thereto. तत्रैव राज्यसभायामपि अद्य अनेकानि महत्वपूर्णानि विधायिकार्याणि सूचीबद्धानि सन्ति। तत्र गतदिने विपक्षिसदस्यैः कोलाहलः कृतः, येन उच्चसदनस्य कार्यजातं बाधितं गतम्। राममन्दिर भ्रष्टाचार प्रकरणस्य नीट प्रश्नपत्र प्रकरणस्य विरोधे प्रदर्शनं कृतवत्सु छात्रेषु आरक्षिबलानां कार्याचरणं च विरुध्य विपक्षिसदस्याः अत्यधिकं कोलाहलं कृतवन्तः। एतदनन्तरं राज्यसभायाः कार्यजातं मध्याह्नं यावत् बाधितं गतम्।
ततः परं विपक्षस्य तुमुलकोलाहलमध्ये सूक्ष्म लघु मध्यमोद्यम विकास संशोधन विधेयकं ध्वनिमतेन पारितं गतम्, अथ सदनस्य कार्याचरणं स्थगितं कृतं गतम्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या साम्प्रतम् ओडिशा राज्यस्य यात्रायामस्ति। अद्य यात्रायाः द्वितीये दिने राष्ट्रपतिवर्या भुवनेश्वरनगरात् ब्रह्मपुरं यावत् रेलयानेन यात्रां कुर्यात्। तप्तपानी इत्यत्र मातुः कन्धुनीदेव्याः मन्दिरे अथ शिवमन्दिरे दर्शनमपि कुर्यात्। तावत् राष्ट्रपतिवर्या यात्रायाः प्रथमे दिने अर्थात् गतदिने राष्ट्रपतिवर्या तत्र कटकनगरे जगद्गुरु कृपालु विश्वविद्यालयस्य उद्घाटनम् अकरोत्। तत्रैव राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य नवदिल्ल्यां लाजपत नगरे स्थिते लाजपत भवने उत्कलमणि पण्डित गोपबन्धुदासस्य प्रतिमां गतदिने तत्र अनावृतवती। अत्रावसरे राष्ट्रपतिवर्या लाला लाजपत रायवर्यस्य प्रतिमायां पुष्पाञ्जलिं समर्पयत्। कार्यक्रमस्य आयोजनं लोकसेवकमण्डलपक्षतः कृतं गतम् आसीत्। समारोहे अत्र लोकसभा सांसदः अथ भाजपा इत्येतस्य दलस्य वरिष्ठः नेता धर्मेन्द्र प्रधानः, केन्द्रीयमन्त्री जुएल ओरामः, भाजपा दलस्य नेता बैजयन्त पाण्डा इत्येषः अथ अनेके गणमान्याः उपस्थिताः अभवन्। कार्यक्रमे पंडित गोपबन्धुदासेन अथ लाला लाजपत रायवर्येण राष्ट्रनिर्माणाय, समाजसेवायै, स्वतन्त्रतान्दोलनाय च कृतं गतं योगदानं सविशेषं स्मृतं गतम्। उत्कलमणि गोपबन्धुदास जी की मूर्ति का यहाँ पर अनावरण किया गया और ये दिल्ली में पहली मूर्ति है उनकी जिसका अनावरण किया गया है। और शायद दिल्ली के लोग कम जानते होंगे उनके बारे में, उत्कलमणि जी के बारे में। उत्कलमणि गोपबन्धुदास बेसिकली तो उड़ीसा के थे, लेकिन वो बहुत बड़े समाज सेवक थे और राष्ट्रभक्त थे। उड़ीसा राज्य का निर्माण जो किया गया वो उन्हीं के उससे किया गया था। समुद्र प्रदक्षिणा इत्येतस्य सेनात्रयस्य सर्वमहिला वैश्विक नौकायनाभियानस्य ऐतिहासिक सफलतायाः अनन्तरं महिलादलं राष्ट्रपतिपदासीनां द्रौपदी मुर्मुवर्यां राष्ट्रपतिभवने गतदिने मिलितवत्। अनेन महिला नाविकदलेन विश्वस्य संकटपूर्णां समुद्रसीमां लङ्घयता 25,000 मील् परिमितस्य दूरता सम्पूरिता। अस्मिन् उत्कृष्टोपलब्धौ राष्ट्रपतिवर्या महिलादलस्य साहसस्य उत्साहस्य भूरिशः प्रशंसां कृतवती। लद्दाख, जम्मूकश्मीर, हिमाचल प्रदेश, उत्तराखण्ड राज्यानां पर्वतीयेषु क्षेत्रेषु जनगणनायाः द्वितीयं चरणं सेप्टेम्बर् मासस्य प्रथमदिनाङ्कतः अन्तिमदिनाङ्कं यावत् प्रवर्तयिष्यते। केन्द्रप्रशासनेन एतस्मिन् सम्बन्धे अधिसूचना प्रकाशिता अस्ति। द्वितीयचरणस्य जनगणनायाः अनन्तरं तत्र अक्टोबर् मासे पुनरीक्षणपरं कार्यं प्रचालयिष्यते। अवधेयमस्ति यत् ऐषमः जनगणनायां जातिसम्बद्धानि विवरणानि अपि एकत्रीकरिष्यन्ते। केन्द्रीयमन्त्रिमण्डलेन जनगणनायै 700,000 कोटिरूप्यकाणि अभिस्वीकृतानि सन्ति। षोडशे भारतीयाङ्गदान दिवसावसरे केन्द्रप्रशासनेन देशव्यापी जुग जुग जियो इत्याख्यस्य अभियानस्य आरम्भः कृतः। अभियानस्य उद्देश्यम् अङ्गदानं प्रति जनेषु जागरूकता संवर्धनम् अथ अङ्गदानस्य सङ्कल्पनार्थं प्रेरणाप्रदानमिति अस्ति। एतस्मिन् अवसरे केन्द्रीय स्वास्थ्य राज्यमन्त्री पदासीना अनुप्रिया पटेल इत्यसौ देशवासिभिः अङ्गदानार्थं निवेदनं कृतवती। अनया कथितं यत् प्रधानमन्त्रिणः नरेन्द्रमोदिनः अङ्गदानार्थं कृतनिवेदनस्य व्यापकप्रभावः अशेषे हि देशे दृश्यते। अत्रान्तरे ई-प्रत्यारोपण प्लेटफॉर्म इत्येतस्य मञ्चस्य शुभारम्भः अपि जातः। एतस्मिन् कार्यक्रमे अङ्गदान कृतवद्भ्यः परिवारेभ्यः सम्माननमपि प्रदत्तं गतम्। हमने आज इस अवसर पे जुग जुग जियो अभियान को प्रारंभ किया है। ये अभियान देश के आम जनमानस के बीच में अंगदान के महत्व को लेकर जाएगा और मेरा सभी देशवासियों से यही कहना है कि हमारे
इतिहास में अंगदान को हमेशा महादान के रूप में देखा गया है। भारत के अंदर ऐसी परंपराएं रही हैं और आज की जीवन शैली में ये आम बात हो गई है कि लोगों को एंड स्टेज ऑर्गन फेलियर का सामना करना पड़ रहा है। इसलिए जुग जुग जियो जैसे अभियान, ये भारत सरकार की एक कोशिश है जिसमें तमाम राज्य सरकारें हमारे साथ हैं कि ज़्यादा से ज़्यादा लोग अंगदान कर सकें। पश्चिम एशिया क्षेत्रे प्रवर्तमानाः कूटनीतिकप्रयासाः पुनः विफलतां गताः। तत्र ईरान देशमालक्ष्य डोनाल्ड ट्रम्प इत्येषः कठोरः दृष्टिं गतः। असौ उक्तवान् यत् ईरान मिथ्याधिकारपरं वक्तव्यं प्रकाशयति। असौ नैव तत्र परमाण्वास्त्रं निर्मातुं शक्नोति इत्यपि डोनाल्ड ट्रम्प इत्येषः प्रतिपादितवान्। तत्रैव स्यूटा इत्यत्र अवैधा प्रवासनविषये चर्चायै यूरोपीयसङ्घस्य आपत्कालिकोपवेशनम् अद्य समाचरितं स्यात्। यूरोपीयसङ्घस्य सदस्यदेशाः तत्र कठोरकार्याचरणपरम् अभियाचनं तत्र कृतवन्तः। देशस्य विविधेषु भागेषु प्रावृट् प्रभावः वर्धमानः अस्ति। ऋतुविज्ञानविभागेन देशस्य उत्तर पूर्वोत्तर मध्य पश्चिम दक्षिणवर्तिराज्येभ्यः अतिवृष्टेः जनसञ्चेतना प्रकाशिता अस्ति। तत्रैव विभागेन कथितं यत् आगामि 7 दिनानि यावत् एतेषु एव क्षेत्रेषु महती वृष्टिः अनुमिता अस्ति। अपरत्र अद्य असम, मेघालय, पश्चिमबङ्गाल, सिक्किम राज्येषु अपि अत्यधिकवृष्टिः भवेत् इति अनुमानमस्ति। एतेन साकमेव पश्चिमवर्ति भारतस्य कोङ्कण गोवा नगरयोः अथ दक्षिणवर्ति भारतस्य केरल, तटीय कर्णाटक, दक्षिण कर्णाटक इत्येतेषु स्थलेषु अपि अत्यधिकवृष्टेः सम्भावना अस्ति। क्रीडावार्तायां ग्लास्गो राष्ट्रमण्डलक्रीडासु भव्य प्रदर्शन कृतवताम् अथ स्वर्णपदक प्राप्तानां भारतीय मुष्टामुष्टिक्रीडकानां दिल्ली विमानस्थानके ह्यः भव्यं स्वागतं समाचरितं गतम्। एते क्रीडकाः समवेतस्वरेण कथितवन्तः यत् एशियन् गेम्स् प्रतियोगिता साम्प्रतम् अस्माकं लक्ष्यमस्ति। एतेन सहैव एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।